श्री राम रक्षा स्तोत्र मंत्रस्य बुध कौशिक ऋषि श्री रंता राम चंद्र देवता दुष्टुप चंदा श्री सीता सती श्रीमत हनुमान कीलकम श्री राम चंद्र कृपेते जय जय संक्रमन्ति दिलियोगाः ध्यानम ध्याये ध्याजारु बाहुं धृतशरधनुषं बद्धपद्मासनस्तं प्रीतं वासे वसानं नवकमलदल स्वर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलविरलं लोचनं मीरदाभं नानालङ्कारदीप्त्यं दलतमूर्जता नमं रामचन्द्रम् नाथस्य शतकोटि प्रविस्तरम् एकैकाक्षरम् पुंसा महापातकनाशनम् ध्यात्वा नीलोत्पलक्षामम् रामम् राजीवलोचनम् जानकी वल्लभम् एकम् जटामृतवन्दितम् सासीतून धनुर्बाणम् नासी मुक्तम् करान्तकम् सलीलया जगत्रातु विश्वमित्रप्रियश्रुति प्राणं पातु मखत्राता मम सौमित्रिवत्सला जिह्नानिध्यानिधिः पातु स्कन्दो भगमण्डिता सन्दो दिव्यायुधिः पातु भुजो भग्नेशकार्वता करोदिका पतिः पातु हृदयं जामजग्विदित् दं पातु खरध्वंसी नाभिज्ञानवदाशया सुग्रीवेशपतिः पातु सतैः कुरुरुदमः पातु पातुरुमिश्रीध पातु रामो सुपुत्री विजयी विजयी भवे राम भद्रेति रामचन्द्रेति मासुरे भुक्ति च विन्दति जगज्जयते नयन्तेन राम नाम्नाभिरक्षितम् यत्तम् तेन नानेकस्य सकलापदाम् अभिरामस्ति लोकानाम् रामस्यभूतसम्पन्नो सुकुमारो महाबलो कलिकविशालाक्षो क्षीरविश्रान्तिनाम्बरो तृमूलाशिनो दान्तो तापसो ब्रह्मचारिणो सुतोदेशेको हन्तारो प्राये कार्णो रघुत्तम आपदर्शकुशा वक्षाय कमलाम लक्ष्मणा कवची फणि चाप बाणो धरो युवा लक्ष्मणाय द्रौपदी कापुस्तम् पुरुष पूर्णो कौसल्येयो रघुत्तमः पुराण पुरुषोत्तमा जानकी वल्लभ श्रीमा अप्रमेय पराक्रमा
इत्येतानि जपे नित्यम् मद्भक्तम् श्रद्धयान्विता अश्वमेधाधिकम् पुण्यम् सम्प्राप्नोति न संशया नामम् दुर्वादनः श्यामम् परमाक्षम् प्रीतवासवम् स्वन्ति नाम दुर्दिव्यै मते संसारिणो नरा कामम् नशन्तम् सुहृदम् मृतम् तापतिम् सुन्दरम् आहुस्तम् पुरुषम् विधिम् पुण्यम् यत्प्रियम् धार्मिकम् राजेन्द्रम् सत्यसङ्गम् श्यामलम् शान्तमूर्तिम् गोपाभिरामम् कुन्तलयुक्तम् शान्तम् रावणारिम् रामाय रामभद्राय रामचन्द्राय एकसि रघुनाथाय नाथाय सीताया हृदये मम राम राम रघुनन्दन राम राम श्रीराम राम सरत श्रीराम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम जनकम् नम राम राम श्रीराम राम चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ सर्वां कृते रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र नैनं जने रामचन्द्र दयालु नैनं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य रामे तु जनकात्मजा कृतो रामकेयस्य मन्दनम् अभिरामम् रणरङ्गधीरम् आजीवनेत्रम् रघुवंशनाथम् कारुण्यरूपम् करुणाकरम् तम् श्रीरामदूतम् शरणम् प्रपद्ये मारुतितुल्येगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजम् वानरयूतमुख्यम् श्रीरामदूतम् शरणम् प्रपद्ये सन्तम् राम रामेति सन्तम् मधुराक्षरम् कारुण्यकृपा शाखा वन्दे वाल्मीकिकोकिलम् आपदामतहर्तारम् दातारम् सर्वसम्पदा लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् अञ्जनम् नमदूतानाम् अर्जनम् नमदूतानाम् राम रामेति गर्जनम् रामो राजमणि सदा विजयते रामम् रमेशम् भजे रामे चित्मीयता चिराचरचमु रामाय तस्मै नमः रामोऽभिनोति परायणम् परतरम् रामः सदाशोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरम् राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम भराणमे इति श्रीरामसिक ऋषि श्रीरामशस्त्रास्तोत्रम् सम्पूर्णम् श्री श्री रामचन्द्राय नमः।